पितृभक्तिः। सुन्दरः कश्चन अनुक्तग्राही आसीत्। सः स्वस्य अभिप्रायानुसारम् एव कार्याणि करोति स्म, न तु ज्येष्ठानां वचनानुसारम्। एतेन कारणेन सुन्दरस्य पितुः पुरन्दरस्य बहु दुःखं भवति स्म। पुरन्दरः बुद्धिमान् उत्तमः च आसीत्, परन्तु सः अपि अनुक्तग्राही एव। अतः एव सः गुणः पुत्रे अपि अस्ति इति जनाः वदन्ति स्म। यद्यपि अहम् अनुक्तग्राही, तथापि अहं सम्प्रदायानुयायी अस्मि। मयि पितृभक्तिः अधिका अस्ति। अद्यतनस्य मम सुखजीवनस्य कारणं पितृभक्तिः एव अस्ति। मम एतम् अनुभवं पुत्रः ज्ञास्यति चेत् पर्याप्तम्। ततः सः महान्तं लाभं प्राप्नुयात् इति वदति स्म पुरन्दरः। सुन्दरः अन्येषाम् अनुभवात् विवेकं प्राप्तुं न इच्छति स्म। सर्वम् अपि स्वानुभवात् एव ज्ञातुम् इच्छति स्म सः। बाल्यकाले अग्निः दहति इति एतं विषयम् अन्येषां मुखात् श्रुत्वा न विश्वसितवान् आसीत् सः। स्वयं स्पृष्ट्वा एव ज्ञातवान् आसीत्। तारुण्ये ग्रामस्य कूपे मकरः अस्ति इति विषयं श्रुत्वा स्वयं कूपे अवतीर्य तीर्त्वा आगतवान् आसीत्। अदृष्टवशात् सः मकरात् रक्षितः आसीत्। परन्तु सुन्दरस्य एतेन गुणेन कश्चन लाभः अपि जातः आसीत्। तस्मिन् ग्रामे शान्ता नाम काचित् विधवा स्त्री एकस्मिन् महति गृहे वसति स्म। सा यदा मृता तदा तस्याः बन्धुः तस्य गृहस्य विक्रयणं कर्तुम् इष्टवान्, किन्तु तस्मिन् गृहे सीता पिशाचीरूपेण वसति इति किंवदन्ती आसीत्। यद्यपि सः बन्धुः न्यूनमूल्येन एव तत् गृहं विक्रेतुं सिद्धः आसीत्, तथापि तस्य क्रेतारः केऽपि न लब्धाः आसन्। सुन्दरः तत् गृहं क्रेतुम् इष्टवान् आसीत्, परन्तु पिता न अङ्गीकृतवान् आसीत्। अतः सुन्दरः तस्मिन् गृहे रात्रित्रयम् एकाकितया एव वासं कृत्वा तस्मिन् गृहे कापि पिशाची नास्ति इति निरूपितवान् आसीत्। तदा पुरन्दरः तद् गृहं क्रीतवान् आसीत्। पुत्रस्य कारणेन लाभः जातः इति पुरन्दरस्य महान् सन्तोषः जातः आसीत्। परन्तु तदनन्तरदिनेषु सुन्दरः पितुः वचनं किञ्चित् अपि न श्रुतवान् आसीत्। पुरन्दरस्य 10 एकर् परिमितं क्षेत्रम् आसीत्। तत्र पुरन्दरः एव उत्तमरीत्या कृषिं करोति स्म। तां भूमिं पुत्राय दत्त्वा तेन क्रियमाणं क्षेत्रवर्धनं द्रष्टव्यम् इति पुरन्दरस्य इच्छा आसीत्। परन्तु सुन्दरस्य चिन्तनम् एव भिन्नम् आसीत्। कृषिक्षेत्रे यद्यपि परिश्रमः क्रियते, तथापि महान् लाभः तु ततः न प्राप्यते। यदि वाणिज्यं क्रियते तर्हि एकवर्षाभ्यन्तरे एव प्रभूतं धनं सम्पाद्य वैभवपूर्णजीवनं यापयितुं शक्यते इति चिन्तयन् सुन्दरः कदाचित् पितरम् उद्दिश्य, किञ्चित् क्षेत्रं विक्रीय वाणिज्यार्थं यदि मूलधनं भवान् दास्यति तर्हि वाणिज्यस्य आरम्भं करिष्यामि इति उक्तवान्। तदा पुरन्दरः, पुत्र, वाणिज्यम् अस्माकं वंशस्य वृत्तिः न। नीतिन्यायादिविषये अस्माकं विश्वासः अस्ति। वाणिज्ये वञ्चनम् अनिवार्यम्। बहुवारम् असत्यकथनमपि अनिवार्यं भवति तत्र। तद्विना तत्र प्रगतिः न भविष्यति। भवान् कृषिकार्यमेव यदि करिष्यति तर्हि मम अनुभवस्य साहाय्यम् अपि स्वीकर्तुं शक्यते इति हितवचनानि उक्तवान्। पितुः वचनं श्रुत्वा सुन्दरः हसन्, यदि आवश्यकता भविष्यति तर्हि
वाणिज्यसूक्ष्माणि सर्वाणि अहं ज्ञास्यामि। वाणिज्ये प्रगतिनिमित्तं सर्वम् अपि कर्तुं सिद्धः अस्मि। भवतः अनुभवस्य आवश्यकता तु मम नास्ति। यदि कृषिकार्यम् एव करिष्यामि तर्हि अपि अहं भवतः अनुभवस्य उपयोगं न करिष्यामि। वाणिज्यक्षेत्रे तु भवतः अनुभवः नास्ति एव, अतः एतस्य चिन्तनमेव त्यजतु इति उक्तवान्। सुन्दरस्य माता सीता अपि पुत्रस्य वचनं गर्वेण एव प्रोत्साहितवती। मम वचने एतस्य किञ्चित् अपि श्रद्धा नास्ति किल इति चिन्तयन् खेदं प्राप्तवान् पुरन्दरः। क्षेत्रविक्रयणविषये पुरन्दरस्य अङ्गीकारः सुतरां न आसीत्। 5 एकर् परिमितं क्षेत्रं कुत्रचित् क्रेतव्यम् इति मत्वा यद् धनं स्थापितम् आसीत् तत् एव धनं पुत्राय दत्त्वा भवतः इच्छानुसारम् एतस्य उपयोगं करोतु इति उक्तवान् पुरन्दरः। ततः सुन्दरः वाणिज्यम् आरब्धवान्। आदौ उत्तमलाभः अपि तेन प्राप्तः, परन्तु तस्य रक्षणार्थं तेन असत्यकथनं, नीतिरहितं वञ्चनायुक्तव्यवहारादिकं च करणीयम् आपतितम्। किन्तु तेन कारणेन वर्षाभ्यन्तरे एव सः प्रभूतं लाभं प्राप्तवान् आसीत्। एतेन सन्तुष्टः पुरन्दरः भवान् वाणिज्ये नितरां समर्थः अस्ति। भवान् असमर्थः इति मया चिन्तितम् आसीत्। यदि भवान् इच्छति तर्हि समग्रम् अपि क्षेत्रं विक्रीय वाणिज्यवर्धनं करोतु। अहम् अपि भवतः वाणिज्ये अंशभागी भवितुम् इच्छामि इति उक्तवान्। एतत् वचनं श्रुत्वा सुन्दरः कुपितः जातः। सः पितरम् उद्दिश्य, भवान् नीतिन्यायादिविषयेषु केवलं वदति, परन्तु वस्तुतः धनम् एव प्रमुखम् अस्ति भवतः दृष्ट्या। अनीतिवञ्चनादयः यद्यपि धनम् आनयन्ति तथापि सन्तोषं न जनयन्ति इति अनुभवेन ज्ञातवान् अस्मि। इतोपि वर्षं यावत् वाणिज्यं करिष्यामि। यदि तदा अपि लाभं प्राप्तुं शक्ष्यामि तर्हि अग्रे नेष्यामि, अन्यथा कृषेः एव आरम्भं करिष्यामि। तावत्पर्यन्तं कामपि मम अंशभागिरूपेण न स्वीकरोमि इति निश्चयस्वरेण उक्तवान्। मम वचनं किञ्चिदपि न शृणोति एव एषः। एतस्मिन् पितृभक्तिः एव नास्ति इति खेदेन पत्नीम् उक्तवान् पुरन्दरः। पुनः एकवर्षाभ्यन्तरे सुन्दरः वाणिज्ये महतीं हानिम् अनुभूतवान्। अतः सः वाणिज्यं परित्यज्य कृषिकार्यम् एव आरब्धुम् इष्टवान्। एतेन पुरन्दरस्य सन्तोषः एव जातः, परन्तु सुन्दरः पित्रा अनुसृतां पद्धतिम् अनुसर्तुं न इष्टवान्। यस्मिन् क्षेत्रे व्रीहिः अस्ति तत्र तमाखोः, आम्रस्य च वाटिका निर्मातव्या। नारिकेलस्य सस्यानि अपि वर्धनीयानि इति पितरं सूचितवान् सः। विद्यमानवाटिकायाः नाशः किमर्थं करणीयः? अन्यत् क्षेत्रम् एव क्रीत्वा तत्र भवदिच्छानुसारं कृषिं कर्तुं शक्यते इति उक्तवान् पिता। तत् सुन्दरः न अङ्गीकृतवान्। एवमेव चेत् अस्माकं सर्वनाशः भविष्यति इति पत्नीम् उक्तवान् पुरन्दरः। तदा पत्नी खेदरहितस्वरेण, अस्माकं ललाटलिप्यनुगुणं सर्वं भविष्यति, परन्तु भवान् पुत्रस्य मनसि खेदं न जनयतु इति उक्तवती। पत्न्याः वचनं सुन्दरः न इष्टवान्। सः पुनः पुनः पुत्रं हितवचनानि वक्तुं व्यर्थप्रयत्नं कृतवान्। ततः किमपि फलम् अप्राप्नुवन् सः अन्ते उक्तवान्, यावत् अहं जीवामि तावत् मम इच्छानुसारम् एव मम क्षेत्रे कार्यं भवेत्। यदि आवश्यकं तर्हि भवान् स्वसन्तोषार्थम् अन्यत् क्षेत्रं क्रीत्वा तत्र यथा इच्छति तथा कृषिं करोतु इति उक्तवान्। सुन्दरः अपि तदर्थं सिद्धः एव आसीत्। तस्मिन् ग्रामे
चन्नकेशवः नाम कश्चन प्रसिद्धः कृषिकः आसीत्। तस्य 100 एकर् परिमितं क्षेत्रम् आसीत्। तस्य एकमात्री पुत्री पद्मा सुन्दरस्य व्यक्तित्वात् आकृष्टा आसीत्। सुन्दरम् एव वृणोमि इति दृढस्वरेण वदति स्म सा। चन्नकेशवः सुन्दरम्, यदि भवान् मम पुत्रीं परिणेष्यति तर्हि भवते 10 एकर् परिमितं क्षेत्रं दास्यामि। तत्र भवान् यत् इच्छति तत् वर्धयितुं शक्नोति इति उक्तवान् आसीत्। सम्बन्धः उत्तमः एव आसीत्, परन्तु तत्र कश्चन क्लेशः अपि आसीत्। चन्नकेशवः पुरन्दरः च वैरिणौ आस्ताम्। परस्परसम्भाषणं परस्परमुखदर्शनं वा न कुरुतः स्म तौ। अतः चन्नकेशवः, भवान् यदि मम पुत्रीं वृणोति तर्हि मातापितृभ्यां सह वासं कर्तुं न अर्हति। अन्यस्मिन् एव गृहे भवता स्वपत्नीकेन वासः करणीयः इति उक्तवान् आसीत्। यदि पिता अन्यत् क्षेत्रं क्रीत्वा कृषिं करोतु इति उक्तवान्, तदा सुन्दरः चन्नकेशवस्य पुत्र्याः विषयं चन्नकेशवेन सूचितान् नियमान् च मातापितरौ उक्तवान्। पुत्रसपत्नीकः अन्यत्र वासं करिष्यति इति वार्ता एव आघातकरी आसीत् सीतायाः दृष्ट्या। पुत्रस्य मनसि आगतं विचारं परिवर्तयितुं न शक्यते इति स्पष्टं जानाति स्म सीता, किन्तु पुत्रवियोगम् अपि सोढुं न शक्नोति स्म सा। इदानीं किं करणीयम् इति बहुधा चिन्तितवती सा दूरबन्धुं गोविन्दं स्मृतवती। तस्मिन् एव दिने गोविन्दस्य गृहं गत्वा स्वस्य समस्यां निवेदितवती चापि। एषः गोविन्दः दूरसम्बन्धेन एतस्याः अग्रजः एव आसीत्। तस्य समीपे एकं विशिष्टं मूलकम् अस्ति इति किंवदन्ती श्रूयते स्म। तस्य प्रभावेण यस्य कस्यापि मनसः परिवर्तनं कर्तुं सः शक्तः आसीत्। तदर्थं जनैः दिनद्वयं यावत् तस्य समीपं गन्तव्यं भवति स्म। द्वितीयवारं यदा गम्यते स्म तदा एव व्यक्तौ प्रभावः भवति स्म। सीतायाः मुखात् सर्वं श्रुत्वा गोविन्दः उक्तवान्, यत् कृतं तद् भोक्तव्यम् इति ज्येष्ठाः उक्तवन्तः सन्ति। भवती एकमात्रपुत्र्याः विवाहं कृत्वा कीदृशमार्गदर्शनं कृतवती? पृथक् गृहं करणीयम् इति खलु? ततः पुत्र्याः श्वश्रूश्वशुरौ नितरां खिन्नौ। तयोः शापस्य फलम् एतत्। प्रथमं भवती उत्तमभावनया पुत्र्याः मार्गदर्शनं करोतु। तेन भवत्याः कुटुम्बस्य हितं साधितं भविष्यति इति उक्तवान्। एतस्मिन् विषये सम्भाषितुम् अहम् अत्र न आगता। सुन्दरे पितृभक्तिः लेशमात्रेण अपि नास्ति। तस्मिन् पितृभक्तिः जागरिता यथा भवेत् तथा करोतु इति प्रार्थयितुम् आगता अस्मि इति विषयपरिवर्तनं कुर्वती उक्तवती सीता। अस्तु, तदर्थं योग्यं प्रयत्नम् अहं करिष्यामि, परन्तु यावत् पुत्र्याः विषये भवत्याः भावना परिवर्तिताः न भवन्ति तावत् पुत्रस्य विषये भवत्याः इच्छानुसारं किमपि न भविष्यति। एतत् स्मरतु इति उक्तवान् गोविन्दः। पुत्र्याः विषयस्य प्रस्तावः इदानीं सर्वथा अनुचितः। पुत्रे परिवर्तनम् आनेतव्यं चेत् पुत्र्याः विषये मम भावनाः परिवर्तनीयाः इत्येव नास्ति। मम पुत्रः दिनद्वयं भवत्समीपम् आगमिष्यति चेत् सिद्ध्यति खलु कार्यम्। द्वितीये दिने भवतः मूलिका तस्मिन् परिवर्तनं जनयिष्यति एव। प्रथमदिने अहं कथञ्चित् तं भवत्समीपं प्रेषयिष्यामि। भवान् तस्य पुरतः तदीयं पितरं सम्यक् निन्दतु। ततः अनन्तरदिने तस्य उपस्थितिः भवत्समीपे अवश्यं भविष्यति इति उक्तवती सीता। यद्यपि मया प्रयत्नः करिष्यते तथापि तस्य बुद्ध्यानुसारमेव सर्वं प्रचलिष्यति।
मम प्रयत्नं तु अहं करिष्यामि एव, भवती गत्वा आगच्छतु इति उक्तवान् गोविन्दः। सुन्दरस्य माता गृहं गत्वा प्रवृत्तं पतिम् उक्त्वा, भवान् चिन्तां त्यजतु, सर्वम् अपि सम्यक् भविष्यति इति उक्तवती। एतावत्पर्यन्तं यद्यपि तस्मिन् पितृभक्तिः न दृष्टा, तथापि अधिकां चिन्तां न प्राप्तवती आसीत् भवती। सः एव मत्तः बुद्धिमान् इति चिन्तनम् आसीत् भवत्याः। इदानीं सः गृहतः दूरं गच्छन् अस्ति इति कारणतः भवती गम्भीरचिन्तनं कुर्वती अस्ति इति भाति इति पत्नीं दृष्ट्वा उपहसितवान् पुरन्दरः। किं मम उपहासेन पुत्रः अस्मत्तः दूरं यथा न गच्छेत् तथा करणं कथम् इति खलु प्रकृतिचिन्तनम्। तद्विषये भवता किं वा कृतम्? अहम् एव अग्रजं स्मृत्वा तत्समीपं गत्वा आगतवती। तथा करणीयम् इति भवतः मनसि तु न आगतम्। अलं चर्चया समस्या उभयोः अपि समाना, अतः अग्रे किं करणीयम् इति चिन्तयाम तावत् इति उक्तवती सीता। ततः तौ दम्पती परस्परं समालोचनं कृत्वा पुत्रम् आहूय, भवता पृष्टम् अस्माभिः कदापि न तिरस्कृतम्। विवाहस्य विषये अपि अस्माभिः अन्यथा न उच्यते, अतः आवयोः एकं वचनं पालनीयं भवता। अद्य भवता स्वस्य मातुलस्य गोविन्दस्य गृहं गत्वा आशीर्वादं प्राप्य आगन्तव्यम्, ततः सर्वं सम्यक् भविष्यति इति प्रीत्या उक्तवन्तौ। सुन्दरः पित्रोः वचनानुसारं गोविन्दस्य समीपं गतवान्। गोविन्दः सुन्दरात् सर्वान् विषयान् ज्ञात्वा, भवतः माता सत्सम्प्रदायादिकं न जानाति, पुत्र्याः दुर्बोधनं कृतवती अस्ति सा, तादृशी सा स्नुषां कदापि सम्यक् न द्रक्ष्यति, अतः पृथक् गृहं करणीयम् इति यद्भवान् चिन्तयन् अस्ति तत् सुष्ठु एव। भवतः पिता कीदृशः इति तु ग्रामे सर्वे जानन्ति एव। तादृशस्य पितुः समीपे स्थित्वा अपि भवान् एतावान् उत्तमः अस्ति इति तु महतः सन्तोषस्य विषयः। भवदृशस्य पुत्रस्य सेवां प्राप्तुं भवतः पिता योग्यः न इति कारणतः एव भगवान् भवता एतादृशं निर्णयं स्वीकारितवान् अस्ति इति वदन् पुरन्दरं बहुधा निन्दितवान्। तदा सुन्दरः असहनया, एतत् सर्वं भवान् मां किमर्थं वदति? भवतः आशीर्वादं प्राप्तुं मातापितरौ माम् अत्र प्रेषितवन्तौ स्तः इति उक्तवान्। भवतः पिता उत्तमकालम् अपि ज्ञातुं न शक्नोति इति भाति। इदानीम् अशुभकालः अस्ति, श्वः प्रातः सुमुहूर्तः अस्ति, अतः तदा आगच्छतु, आशीर्वादं कृत्वा प्रेषयिष्यामि इति उक्तवान् गोविन्दः। सुन्दरः ततः कोपेन गृहं प्रत्यागतवान्। प्रवृत्तं सर्वं मातापितरौ उक्त्वा, मयि आत्मविश्वासः अस्ति, अतः मम बुद्ध्यानुसारं सर्वं करोमि। मयि मातापित्रोः विषये महती भक्तिः अपि अस्ति। तयोः निन्दनम् अहं कदापि न सहे। यः मम मातापित्रोः निन्दनं करोति तस्य आशीर्वादं प्राप्तुम् अहं न इच्छामि। पुनः मातुलगृहं गच्छतु इति भवद्भिः कदापि न वक्तव्यम्। तावदेव न, भवद्भिः तेन सह सम्भाषणमपि न करणीयम् इति कोपेन उक्तवान्। तदा पुरन्दरः पुत्रे पितृभक्तिः अस्ति इति वस्तुस्थितिं ज्ञात्वा मम पुत्रस्य आत्मनि अधिकविश्वासः, अतः सः अन्यस्य वचनस्य पालनं सर्वथा न इच्छति। अतः एव मम वचनम् अपि तिरस्करोति सः, किन्तु तस्मिन् स्थिता पितृभक्तिः तु श्लाघ्या एव इति चिन्तितवान् सः। अन्ते गोविन्दस्य मार्गदर्शनानुसारं पुरन्दरः तस्य पत्नी च दुरभिमानं न्यूनीकृत्य सद्व्यवहारे मनः कृतवन्तौ। तस्मात् तयोः पुत्र्याः जीवनं सुन्दरं जातम्। पुरन्दर चन्नकेशवयोः सम्बन्धः अपि उत्तमः जातः।
एतस्मात् सुन्दरे स्थिता पितृभक्तिः अधिका जाता। सुप्तरूपेण स्थिता सा व्यक्ततां गता अपि। तस्मात् पुरन्दरः अन्ये च महान्तं सन्तोषं प्राप्तवन्तः। कथा समाप्ता।